ओम भूर्भुवः स्वः महाः जनः तपः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् पूर्णमदः पूर्णमिदं पूर्णात् पूर्णस्य मुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते हरिः ओम तस्मै शिवाय गुरुवे नमः अम्बरीशवर्गोविन्दो गोविन्दो प्रत्यक्षपाण्डुरङ्गवर्गोविन्दो गोविन्दो अक्रूरवर्गोविन्दो गोविन्दो पुण्डरीकवर्गोविन्दो ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनाधीतमस्तु मा विद्विषावहै असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृच्छोर्मा अमृतङ्गमय ओम शान्ति शान्ति शान्ति।